संसद भवनस्य सेंट्रल हॉल इत्येतस्मिन् सभागारे अद्य सायंकाले निवर्तमान राष्ट्रपतये रामनाथ कोविंदाय सौप्रस्थानिक समारोह आयोजयिष्यते। एतस्मिन् समारोहे उपराष्ट्रपति एम वेंकैया नायडू, लोकसभाध्यक्ष ओम बिरला, प्रधानमंत्री नरेन्द्र मोदी प्रभृतय संसद सदस्य उपस्थिता भविष्यन्ति। केन्द्रीय गृहमंत्री अमित शाह अद्य गांधीनगरे गुजरात आरक्षिबलस्य कृते वाहनचौर्यस्य दूरभाषायन्त्रचौर्यस्य च ई प्राथमिकी पंजीकरण प्रणाल्याः उद्घाटनं करिष्यति। गुजरात आरक्षिबलस्य नियंत्रण केन्द्रं त्रिनेत्रम् इत्यस्य मानसायां महात्मा गांधी पुस्तकालयस्य नवनिर्मित भवनस्य चापि करिष्यति उद्घाटनं। मध्यप्रदेशस्य बुरहानपुर जनपदः देशस्य प्रथमः प्रमाणितः हर घर जल इति प्रतिगृहं जलमिति जनपदः जातः अस्ति। प्रधानमंत्री उल्लेखनीयोपलब्धि कृते बुरहानपुर जनपद वास्तव्यान् भ्रातृन् भगिनीः जनांच वर्धापितवान्। राष्ट्रीय प्रसारण दिवसः अद्य 27th-21st-century वर्षे जुलाई 23 देशे रेडियो प्रसारणम् आरब्धम् आसीत्। आकाशवाणी भवने आयोजित कार्यक्रमे सूचना प्रसारण मंत्री अनुराग सिंह ठाकुर भविष्यति सम्मेलितः। अपि च क्रीडा वार्तासु, भारतेन वेस्टइंडीज दलं विरुद्ध तिसृणां स्पर्धानां एकदिवसीय क्रिकेट श्रृंखलायाः प्रथमं द्वन्द्वं धावनांकत्रयेण विजयः अधिगतः। एतेन विजयेन सह भारतेन तिसृणां स्पर्धानां एकदिवसीय क्रिकेट श्रृंखलायां शून्यं विरुद्ध एकांकेन अग्रता अधिगता अस्ति। अभिवादये, अहमस्मि मुकुलः द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज वार्ता प्रसारणे। अथ वार्ताः विस्तरेण। संसद भवनस्य सेंट्रल हॉल इत्येतस्मिन् सभागारे अद्य सायंकाले निवर्तमान राष्ट्रपतये रामनाथ कोविंदाय सौप्रस्थानिक समारोह आयोजयिष्यते। एतस्मिन् समारोहे उपराष्ट्रपतिः एम वेंकैया नायडू, लोकसभाध्यक्षः ओम बिरला, प्रधानमंत्री नरेन्द्र मोदी प्रभृतयः संसदः सदस्याः उपस्थिताः भविष्यन्ति। ध्यानस्पदं तथ्यमिदं यत् निवर्तमान राष्ट्रपतेः रामनाथ कोविंदस्य कार्यकालः जुलाई मासस्य 24th-दिनांके पूर्णः भविष्यति। केन्द्रीय गृहमंत्री अमित शाह अद्य गांधीनगरे गुजरात आरक्षिबलस्य कृते वाहनचौर्यस्य दूरभाषायन्त्रचौर्यस्य च ई प्राथमिकी पंजीकरण प्रणाल्याः उद्घाटनं करिष्यति। राज्यस्य गृहमंत्री हर्ष संघवी उक्तवान् यत् वाहनचौर्यस्य दूरभाषायन्त्रचौर्यस्य च कृते जनैः सम्प्रति आरक्षिस्थात्रे नैव गन्तव्यं भविष्यति। एतदर्थम् अन्तर्जालीय प्राथमिकी पंजीकरणम् अपि सम्भविष्यति। प्राथमिक्याः पंजीकरणस्य अष्टचत्वारिंशत् होराभ्यन्तरे एव आरक्षि प्राथमिक्याः पंजीकर्तारं सम्पर्कयिष्यति। मध्यप्रदेशस्य बुरहानपुर जनपदः देशस्य प्रथमः प्रमाणितः हर घर जल इति प्रतिगृहं जलमिति जनपदः जातः अस्ति। जलशक्ति मन्त्रालयस्य अनुसारेण एतद् एकमात्रं तादृशं जनपदम् अस्ति यत्र सर्वेषां जनानां पार्श्वे स्वच्छजलस्य प्राप्तिः सुनिश्चिता अस्ति। जलजीवन अभियानस्य परिकल्पना ग्रामीणभारतस्य सर्वेषु गृहेषु 24th-2000th-वर्षपर्यन्तं गृहेषु जलनालिकामाध्यमेन स्वच्छपर्याप्तजलस्य उपपादनार्थं विहितम् आसीत्। अत्रान्तरे प्रधानमंत्री नरेन्द्र मोदी उल्लेखनीय उपलब्धि कृते ट्वीट सन्देशं कृत्वा लिखितवान् यत् एतद् उल्लेखनीयोपलब्धि कृते बुरहानपुर जनपद वास्तव्याः भ्रातरः भगिन्याः जनाः च वर्धाप्यन्ते। एतत् कार्यं जनानां सामूहिक भावनाः शिवराज चौहान वर्यस्य नेतृत्वे मध्यप्रदेश सर्वकारस्य अभियानत्वेन प्रयास प्रवर्तनं जलजीवन दलं च विना नैव संभवति स्म। बुरहानपुरस्य अस्यै उपलब्धिः केन्द्रीय जलशक्ति मंत्री गजेन्द्र सिंह शेखावतः ट्वीट संदेशं कृत्वा उक्तवान् यत् बुरहानपुरस्य सर्वे नागरिकाः वर्धाप्यन्ते। एकोनविंशत्युत्तरद्विसहस्रतमस्य ऑगस्ट मासं यावत् प्रतिशतं केवलं सप्तत्रिंशन्मितेषु गृहेषु एवं जलं प्राप्तम् आसीत्। परं त्रिवर्षतः अपि अल्पसमये एव 100% मध्यप्रदेशस्य बुरहानपुरं देशस्य प्रथमं प्रतिगृहं जलमिति रूपेण प्रमाणितः जनपदः जातः अस्ति। अपरत्र च मध्यप्रदेशस्य मुख्यमंत्री शिवराज सिंह चौहानः प्रधानमन्त्रिणे नरेन्द्र मोदिने धन्यवादं समर्पयन् उक्तवान् यत् प्रधानमन्त्रीवर्य, भवतः बहुमूल्य शुभकामनानां कृते मध्यप्रदेशस्य विशेषतः च बुरहानपुरस्य जनतापक्षतः हृदयेन कृतज्ञताभावम् अभिव्यञ्जनामि।
भवतः प्रेरणया एव अस्य संकल्पस्य सिद्धि जाता अस्ति। जनसेवायाः समाजस्य उन्नतेः च भवतः पवित्र प्रयासान् प्रपूरयितुं मध्यप्रदेशस्य सर्वकारः संकल्पितः अस्ति। देशे मंकीपॉक्स इति रोगस्य तृतीयं प्रकरणं सम्मुखं आयातम् अस्ति। जुलाई षष्ट्यां यूएई इति संयुक्त अरब अमीरात देशतः मल्लापुरम प्रत्यावर्तिते 35 वर्षीय जने मंकीपॉक्स इति रोगस्य पुष्टिः जाता अस्ति। ज्वरग्रस्ते सति एषः 13 दिनांके चिकित्सालये उपचाराय नीतः आसीत्। 15 दिनांके तस्मिन् तस्य लक्षणं दृग्गोचरितं। तस्य परिवारः अपि निरीक्षणे अस्ति। यः शुक्रवासरे अपि संसदः सदनद्वयस्य कार्याचरणं विपक्षस्य कोलाहलस्य मध्ये आरब्धम्। लोकसभाध्यक्षः ओम बिरलाः विपक्षं सदनस्य सुचारु प्रवर्तनाय वारं वारं निवेदितवान्, किन्तु तथापि विपक्षस्य तुमुल कोलाहलः यथावस्थम् एव प्रवर्तितः। संसदीय कार्यमंत्री प्रहलाद जोशी उक्तवान् यत् प्रशासनं महार्घतायाः विषये परिचर्चायै सज्जम् अस्ति। यथैव कोविड संक्रमिता वित्तमंत्री पदासीना निर्मला सीतारामन वर्या स्वस्थीभूय आगमिष्यति, तथैव सदनयोः चर्चा आयोजयिष्यति। राज्यसभायामपि विपक्षस्य विरोधप्रदर्शनकारणेन कार्याचरणम् अपराह्णे 12 यावत् स्थगितं जातम्। यद्यपि विरोधप्रदर्शने सत्यपि प्रश्नकाले मुख्यविषयेषु सर्वकारेण सदनाय सूचना प्रदत्ता। कृषिराज्यमन्त्री कैलाशचौधरी उक्तवान् यत् मोदीप्रशासनं कृषकाणां विकासाय प्रतिबद्धम् अस्ति, तथा च न्यूनतमसमर्थनमूल्यम् अवलम्ब्य एकस्याः समितेः निर्माणम् अपि अभवत्, यस्यां केन्द्रराज्यप्रशासनानां कृषकाणां च प्रतिनिधयः सन्ति। केन्द्रीय माध्यमिक शिक्षा मण्डलेन यः दशम्याः द्वादश्याः च श्रेण्याः परीक्षापरिणामः घोषितः। द्वादश्याः च श्रेण्याः आहत्य प्रतिशतं 10.1%-92% विद्यार्थिनः उत्तीर्णाः अभवन्। उत्तीर्णछात्रेषु बालकानां संख्या प्रतिशतं 10.2%-95%, बालिकानां च संख्या प्रतिशतं 10.5%-94% अस्ति। दशम्यां कक्षायां प्रतिशतं 10.4%-94% छात्राः उत्तीर्णाः अभवन्, येषु बालिकानां संख्या प्रतिशतं 10.2%-95% अस्ति। तत्रैव बालकानां संख्या प्रतिशतं 10.8%-93% अवर्तत। प्रधानमंत्री नरेन्द्र मोदी परीक्षाम् उत्तीर्णबद्भ्यः सर्वेभ्यः छात्रेभ्यः ट्वीट माध्यमेन वर्धापनानि प्रायच्छत्। निज संदेशे प्रधानमंत्री सर्वेषां सफल भविष्येण सह सुष्ठुतर शैक्षणिक यात्रायाः कामनापूर्वकं विश्वासं व्यक्तवान् यत् सर्वे युवविद्यार्थिनः आगामि समये सफलतायाः नूतनाः कीर्तिमत्ताः स्थापयिष्यन्ति। CBSE मध्ये शीर्षस्थानं प्राप्तकर्तृभिः छात्रैः निज मातृपितृगुरुभ्यः धन्यवादाः समर्पिताः। अष्टषष्टितम राष्ट्रिय चलच्चित्र पुरस्काराः घोषिताः। तन्हाजी द अनसंग वॉरियर इत्याख्यस्य चलच्चित्रस्य कृते अजय देवगनः सर्वश्रेष्ठ नायकत्वेन पुरस्कृतः। अजय देवगनाय एषः पुरस्कारः दक्षिण भारतीय अभिनेत्रा सूर्य इत्यमुना साकं संयुक्तरूपेण प्रदत्तः अस्ति। एषः अजय देवगनस्य तृतीयः राष्ट्रियः पुरस्कारः अस्ति। अजय देवगनम् अतिरिच्य गीतकारः मनोज मुन्तशीरः अपि साइना चलच्चित्रस्य कृते सर्वश्रेष्ठ गीतकारत्वेन पुरस्कृतः अस्ति। अधुना प्रविधितन्त्रेण अतिशयः उन्नतिः कृतः अस्ति। एकस्मिन् अङ्गुलिस्पर्शे एव विश्वस्य समस्ता सूचना अङ्गुली अग्रे नृत्यति। परम् आरम्भिकदिवसेषु जनान् यावत् सूचनाप्रापणस्य श्रेयः रेडियोयन्त्राय एव गच्छति। भारते रेडियोयन्त्रस्य महत्त्वविषये जनान् अवगतीकर्तुं प्रतिवर्षं जुलाई 23 राष्ट्रियप्रसारणदिवसः आयोज्यते। रेडियोयन्त्रं भारतीयजनानां जीवनस्य महत्त्वपूर्णः भागः अस्ति। एतेन भारतस्य दूरस्थक्षेत्रेषु अधुना अपि वार्ताभिः साकं मनोरञ्जनम् अपि प्रसार्यते। रेडियो प्रसारणं जनैः सर्वदा रुच्यते। अद्य लोकमान्य बालगङ्गाधरतिलकस्य जयन्ती अस्ति। महात्मगान्धी तिलकम् आधुनिकभारतस्य निर्माता इति कथयति स्म। स्वराज्यं मम जन्मसिद्धः अधिकारः अस्ति, अहम् एतत् नूनम् एव ग्रहीष्यामि। एतं प्रसिद्धघोषं लोकमान्य बालगङ्गाधरतिलकः दत्तवान्। तिलकस्य जन्म 19वीं शताब्दी 1850 वर्षे महाराष्ट्रस्य रत्नागिरिजनपदे अभवत्। तिलकेन नैकेषु आन्दोलनेषु बलं प्रदत्तम्।
असौ प्रथमः नेता आसीत् यः भाषागत राज्याणां घटनस्य कल्पना कृता आसीत्। दूरदर्शन वाहिन्याः पक्षतः तस्मै भावपूर्णाः श्रद्धाञ्जलयः समर्पयन्ति। भारतेन वेस्टइंडीज दलं विरुद्ध्य तिसृणां स्पर्धानां एकदिवसीय क्रिकेट श्रृंखलायाः प्रथमं द्वन्द्वं धावनांकत्रयेण विजयः अधिगतः। एतेन विजयेन सह भारतेन तिसृणां स्पर्धानां एकदिवसीय क्रिकेट श्रृंखलायां शून्यं विरुद्ध्य एकांकिन अग्रता अधिगता अस्ति। प्रिय प्रेक्षकाः, वार्तावली इति साप्ताहिक कार्यक्रमस्य प्रसारणम् अद्य सायंकाले 6 वादने डीडी न्यूज वाहिन्या भविष्यति। अस्य च पुनः प्रसारणम् रविवासरे प्रातः 7:30 वादने भविष्यति। धर्म अर्थ काम मोक्षाणाम उपदेशम समन्वितम पूर्व वृत्तम तथा युक्तम इतिहासम प्रचक्षते। प्रियाः दर्शकाः, वार्तावल्याः प्रसारणं शनिवासरे सायं 6 वादने भविष्यति। पुनः प्रसारणं च रविवासरे प्रातः 7:30 वादने भविष्यति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनव वार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।